भवतीन्द्रमिन्द्रं भवति भवतीन्द्रमेवैवेन्द्रं भवति भवतीन्द्रमेव इन्द्रमेवेन्द्रमिन्द्रमेव तत्तदेवेन्द्रमिन्द्रमेव तत् तत्तदेवैव तद्भागधेयात् भागधेयात् तदेवैव तद्भागधेयात् भागधेयात् भागधेयात् तत्तद्भागधेयान्न भागधेयात् तत्तद्भागधेयान्न भागधेयान्न भागधेयात् भागधेयान्न च्यामयन्ति च्यामयन्ति न भागधेयात् भागधेयान्न च्यामयन्ति भागधेयादिति भागधेयात् च्यामयन्ति च्यामयन्ति न च्यामयन्ति इन्द्रस्येन्द्रस्य च्यामयन्ति न च्यामयन्ति इन्द्रस्य च्यामयन्ति इन्द्रस्येन्द्रस्य च्यामयन्ति च्यामयन्ति इन्द्रस्य वै वा इन्द्रस्य च्यामयन्ति च्यामयन्ति इन्द्रस्य वै वा इन्द्रस्येन्द्रस्य वै मरुत्वतो मरुत्वतो वा इन्द्रस्येन्द्रस्य वै मरुत्वतः वै मरुत्वतो मरुत्वतो वै मरुत्वतो माध्यन्तिनं माध्यन्तिनं मरुत्वतो वै मरुत्वतो माध्यन्तिनं मरुत्वतो माध्यन्तिनं माध्यन्तिनं मरुत्वतो मरुत्वतो माध्यन्तिनं समनं समनं माध्यन्तिनं मरुत्वतो मरुत्वतो माध्यन्तिनं समनं माध्यन्तिनं समनं समनं माध्यन्तिनं माध्यन्तिनं समनं यद्यत् समनं माध्यन्तिनं माध्यन्तिनं समनं यद्यत् समनं समनं यदिन्द्रायेन्द्राय यत् समनं समनं यदिन्द्राय इन्द्रायेन्द्राय यद्यदिन्द्राय मरुत्वते मरुत्वत इन्द्राय यद्यदिन्द्राय मरुत्वते मरुत्वते मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं पुरोडाशं मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं मरुत्वते पुरोडाशं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालं पुरोडाशमेकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं निर्मपन्ति निर्मपन्तेकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं निर्मपन्ति एकादशकपालं निर्मपन्ति निर्मपन्त्येकादशकपालमेकादशकपालं निर्मपन्ति देवतान् देवतान् निर्मपन्त्येकादशकपालमेकादशकपालं निर्मपन्ति देवतान् एकादशकपालमित्येकादशकपालं निर्मपन्ति देवतान् देवतान् निर्मपन्ति निर्मपन्ति देवतामेवैव देवतान् निर्मपन्ति निर्मपन्ति देवतामेव निर्मपन्ति देवतामेवैव देवतान् देवतामेव तत्तदेव देवतान् देवतामेव तत्तदेवैव तद्भागिनीं भागिनीं तदेवैव तद्भागिनीं तद्भागिनीं भागिनीं तत्तद्भागिनीं कुर्वन्ति कुर्वन्ति भागिनीं तत्तद्भागिनीं कुर्वन्ति भागिनीं कुर्वन्ति कुर्वन्ति भागिनीं भागिनीं कुर्वन्ति समनं समनं कुर्वन्ति भागिनीं भागिनीं कुर्वन्ति समनं कुर्वन्ति समनं समनं कुर्वन्ति कुर्वन्ति समनमेकादशभिरेकादशभिः समनं कुर्वन्ति कुर्वन्ति समनमेकादशभिः समनमेकादशभिरेकादशभिः समनं समनमेकादशभिरुपो वैकादशभिः समनं समनमेकादशभिरुप एकादशभिरुपो वैकादशभिरेकादशभिरुपयन्ति यन्ति वैकादशभिरेकादशभिरुपयन्ति एकादशभिरेकादशभिरुपयन्ति यन्ति वोपयन्ति विश्रेषां विश्रेषां यन्ति वोपयन्ति विश्रेषां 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 यन्ति विश्रेषां वै वै विश्रेषां यन्ति विश्रेषां वै विश्रेषां वै वै विश्रेषां विश्रेषां वै देवानां देवानां वै विश्रेषां विश्रेषां वै देवानां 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 वै वै देवानां भुवतां भुवतां देवानां वै वै देवानां भुवतां देवानां भुवतां भुवतां देवानां देवानां भुवतां तृतीय सवनं भुवतां देवानां देवानां भुवतां तृतीय सवनं भुवतां तृतीय सवनं भुवतां भुवतां तृतीय सवनं यद्यत् तृतीय सवनं भुवतां भुवतां तृतीय सवनं यद् भुवतामित्युभोमतां तृतीय सवनं यद्यत् तृतीय सवनं यद्वैश्वदेवं वैश्वदेवं यत् तृतीय सवनं यद्वैश्वदेवं तृतीय सवनमिति तृतीय सवनं यद्वैश्वदेवं वैश्वदेवं यद्वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवं यद्वैश्वदेवं द्वादशकपालं वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवं वैश्वदेवं द्वादशकपालं निर्भवन्ति निर्भवन्ति द्वादशकपालं वैश्वदेवं वैश्वदेवं द्वादशकपालं निर्भवन्ति वैश्वदेवमिति वैश्वदेवं
द्वादशकपालं निर्भवन्ति निर्भवन्ति द्वादशकपालं द्वादशकपालं निर्भवन्ति देवता देवता निर्भवन्ति द्वादशकपालं द्वादशकपालं निर्भवन्ति देवता द्वादशकपालमिति द्वादशकपालं निर्भवन्ति देवता देवता निर्भवन्ति निर्भवन्ति देवता एवैव देवता निर्भवन्ति निर्भवन्ति देवता एव पवन्ति पवन्ति देवता एवैव देवता देवता एव तत् देव देवता देवता एव तत् देवैव तद्भागिनीस्तदेवैव तद्भागिनीस्तद्भागिनीस्तद्भागिनी कुर्वन्ति कुर्वन्ति भागिनीस्तद्भागिनी कुर्वन्ति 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 भागिनी कुर्वन्ति समनं समनं कुर्वन्ति भागिनी कुर्वन्ति समनं कुर्वन्ति कुर्वन्ति समनं द्वादशभिः समनं कुर्वन्ति समनं द्वादशभिः समनं द्वादशभिरुपयन्ति यन्ति प्राजापत्यं प्राजापत्यै यन्ति गोपयन्ति प्राजापत्यं प्राजापत्यै यन्ति प्राजापत्यं पशुं प्राजापत्यै यन्ति प्राजापत्यं पशुं प्राजापत्यं पशुं प्राजापत्यं पशुमा पशुं प्राजापत्यं पशुमा प्राजापत्यमिति प्राजापत्यं पशुमा पशुं पशुमालभन्ते लभन्ता पशुं पशुमालभन्ते प्रजापतिर्यज्ञस्य Indra
पुत्रेभ्यः पुत्रेभ्यः पिता पुत्रेभ्यो यथा पुत्रेभ्यः पिता पुत्रेभ्यो यथा पुत्रेभ्यः यथा यथेति यथा शिक्षानो अस्मिन् पुरोहोतास्मिन् यामनि पुरोहोतयामनि जीवा यामनि पुरोहोतयामनि जीवा यामनि जीवा यामनि जीवा ज्योतिर्जीवा यामनि जीवा ज्योतिः ज्योतिर्जीवा ज्योतिरसीमहि ज्योतिरसीमहि दीप्यसीमहि ज्योतिरसीमहि दीप्यसीमहि यमुतो मुदैदीत्यमुत आयतामायताममुदैदीत्यमुत आयता षण्मासो मासषडायतामायताकुंषन्मासः षण्मासो ब्रह्मसामं मासषण्मासो ब्रह्मसामं मासो ब्रह्मसामं मासो ब्रह्मसामं भवति ब्रह्मसामं मासो ब्रह्मसामं भवति ब्रह्मसामं भवत्ययमयं भवति ब्रह्मसामं भवत्ययं ब्रह्मसामं भवत्ययमयं भवति भवत्ययं वैवा अयं भवति भवत्ययं वैवा अयमयं वै लोको वा अयमयं वै लोकः वै लोको वै ज्योतिर्लोको वै लोको ज्योतिः ज्योतिर्लोको ज्योतिःप्रजा ज्योतिर्लोको ज्योतिःप्रजा ज्योतिःप्रजा ज्योतिरिमं रसेति ज्योतिरिमं ज्योतिरिममेव तत्तदेवेममिममेव तत् लोकं तत्तल्लोकं पश्यन्तो लोकं तत्तल्लोकं पश्यन्तः लोकं पश्यन्तो विवदन्तः पश्यन्तो लोकं पश्यन्तो विवदन्तः पश्यन्तः पश्यन्तो विवदन्तः पश्यन्तो विवदन्तः आयन्ति विवदन्त